हरिः ओम श्री गुरुभ्यो नमः. These slokas are recorded by separating the stanza word by word for easy learning. Please share your feedback in the comment. Kindly subscribe and share to others. Om Namo Bhagavate Vasudevaya. Om Namo Narayanaaya. श्रीमन्नारायणीयं दशकं 33 श्लोका 3 स द्वादशी व्रतम् अथः स द्वादशी व्रतम् अथः भवत् अर्चन अर्थम् भवत् अर्चन अर्थम् स द्वादशी व्रतमथो भवदर्चनार्थम् स द्वादशी व्रतमथो भवदर्चनार्थम् वर्षं दधौ मधुवनी वर्षं दधौ मधुवनी यमुना उपकण्ठे यमुनोपकण्ठे वर्षं दधौ मधुवनी यमुनोपकण्ठे स द्वादशी व्रतमथो भवदर्चनार्थं वर्षं दधौ मधुवनी यमुनोपकण्ठे स द्वादशी व्रतमथो भवदर्चनार्थं वर्षं दधौ मधुवनी यमुनोपकण्ठे पत्न्या समं सुमनसा महतीं वितन्वन् पत्न्या समं सुमनसा महतीं वितन्वन् पूजां द्विजेषु विसृजन् पशु षष्टिकोटिं पूजां द्विजेषु विसृजन् पशु षष्टिकोटिं पत्न्या समं सुमनसा महतीं वितन्वन् पूजां द्विजेषु विसृजन् पशु षष्टिकोटिं पत्न्या समं सुमनसा महतीं वितन्वन् पूजां द्विजेषु विसृजन् पशु षष्टिकोटिं स द्वादशी व्रतमथो भवदर्चनार्थं वर्षं दधौ मधुवनी यमुनोपकण्ठे पत्न्या समं सुमनसा महतीं वितन्वन् पूजां द्विजेषु विसृजन् पशु षष्टिकोटिं स द्वादशी व्रतमथो भवदर्चनार्थं वर्षं दधौ मधुवनी यमुनोपकण्ठे पत्न्या समं सुमनसा महतीं वितन्वन् पूजां द्विजेषु विसृजन् पशु षष्टिकोटिं स द्वादशी व्रतमथो भवदर्चनार्थं वर्षं दधौ मधुवनी यमुनोपकण्ठे पत्न्या समं सुमनसा महतीं वितन्वन् पूजां द्विजेषु विसृजन् पशु षष्टिकोटिं स द्वादशी व्रतमथो भवदर्चनार्थं वर्षं दधौ मधुवनी यमुनोपकण्ठे पत्न्या समं सुमनसा महतीं वितन्वन् पूजां द्विजेषु विसृजन् पशु षष्टिकोटिम्